कविं कवीनामुपस्रवस्तवो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रीरसान्नमज्ञ स्वाहा ओं गणानां त्वा गणपतिं नमामहे कविं कवीनामुपस्रवस्तवो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रीरसान्नमज्ञ स्वाहा ओं गणानां त्वा गणपतिं नमामहे कविं कवीनामुपस्रवस्तवो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रीरसान्नमज्ञ स्वाहा ओं गणानां त्वा गणपतिं नमामहे कविं कवीनामुपस्रवस्तवो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रीरसान्नमज्ञ स्वाहा ओं गणानां त्वा गणपतिं नमामहे कविं कवीनामुपस्रवस्तवो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः श्रीरसान्नमज्ञ स्वाहा ओं श्रीं क्लीं क्लीं गौं गणपतये वरदवरद सर्वजनं मे वटमालय स्वाहा स्वाहा ओं श्रीं क्लीं क्लीं गौं गणपतये वरदवरद सर्वजनं मे वटमालय स्वाहा स्वाहा ओं श्रीं क्लीं क्लीं गौं गणपतये वरदवरद सर्वजनं मे वटमालय स्वाहा स्वाहा ओं श्रीं क्लीं क्लीं गौं गणपतये वरदवरद सर्वजनं मे वटमालय स्वाहा स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ओं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा।